श्री तो गुरुदत्त तो दत्तदेव जगद्गुरु निष्कलं निर्गुणं वन्दे दत्तात्रेया नमास्तुति सुरीषु वन्दितं देवं त्रयलोके लोके वन्दितं हरिहरत्मभूवन्दं श्रीदत्तात्रेय न मास्तुति ब्रह्मलोकेषु भूतेषु शङ्खचक्रदाधरं पाणिपात्रं धरं देवं दत्तात्रेये नमस्तुति निर्मलं रक्तवर्णा च सुन्दरं चांपि शोभितं सुलोचनाविशालक्ष दत्तात्रेये नमोस्तुति विवितशोभितदेहारुराजितम् अनन्यकरुणाकार दत्तात्रियटपोस्तुते विविधशोभितबालञ्च जटां कुटमण्डितं सुदीप्तकुण्डलकरुणात्र प्रसन्नपतिनं देवं भक्तिभक्तिप्रदायकं राजराज महाराज कार्तिके देवरप्रद्रपद्र कल्याणं दत्तात्रेय अनुमोस्तुति अनुसुयोधराजा च अस्तिमी समर्भव विरक्तयोगिनं सर्वे दत्तात्रेयानुभोस्तुति दिवम्बरतमोषष्ठ ब्रह्मचारे प्रचेचितं यशुदण्डविच्च दत्तात्रय नमोस्तु कदा योगे कदा भोगे बालिलासशोभितं दशभरत्र पङ्क्तिजये श्रीदत्तात्रय नमोस्तु भूतबाताभयोगाद क्रमपीडाविनाशकं தாத்தேயா நமோஷத்தை சத்துஷ பூகர்ஷன்ஷு யாத்தார்க்க வந்தே தேய நமோஷத்தை ரகோபா சர்வா நமோஷத்தை ஜாதின சாட்சிணும் பதிமுகாயகம் ஆத்மூவர் கிருஷ்ண நமோச்சு நோ மதுரவாக்கேய சுதீவரி साक्षात् व्यक्तिस्वयं ब्रह्म दत्तात्रेयी न मोस्तुति प्राणिना सर्वजातिन्ना कर्मपाशाप्रभञ्जकं दत्तात्रेयीस्तुतिसौत्र सर्वकार्यविधायकम् अपुत्रौ लाभते पुत्रौ धनधन्यासमापितं राजामाने भवलक्ष्मी प्राप्तलभुते क्षणात् त्रिसन्द्या जपमानस्य दत्तात्रेयीस्तुति परं तस्य रोगमस्ति न दीर्घायुषी भवेत् तुन्दमूडा किली याशा भीशाचा ब्रह्मा स्वत्र स्वत्र नाती ना नात्र सोंशायो तीक विशंती शलोका ना याशात्र बडेर प्रयात प्रत्या